श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये श्रीरामचरिते उत्तरकाण्डकथानिरूपणं नाम नवमोऽध्यायः। अथाप्तराज्यो भगवान् स लक्ष्मणं जगादराजा तरुणो भवाशु इतीरितस्त्वाह स लक्ष्मणो गुरुं भवत्पदाब्जान्न परं वृणोम्यहम्। न मां भवत्पादनिषेवणैकस्पृहं तदन्यत्र नियोक्तुमर्हसि। न हीदृशः कश्चिदनुग्रहः क्वचित्तदेव मे देहि ततः सदैव। इतीरितस्तस्य तदेव दत्त्वा दृढं समाश्लिष्य च राघवः प्रभुः स यौवराज्ये भरतन्निधाय जुगोपलोकानखिलान् स धर्मकान्। प्रशासतीशे पृथिवी बभूव विरिञ्चलोकस्य समागुणोन्नतौ। जनोऽखिलो विष्णुपरो बभूव न धर्महानिश्च बभूव कस्यचित्। गुणैश्च सर्वैरुदिताश्च सर्वे यथा यथा योग्यतयोच्च नीचाः। समस्तरोगादिभिरुज्झिताश्च सर्वे सहस्रायुष ऊर्जिता धनैः। सर्वे जना नित्यबलोपपन्ना यथेष्टसिद्ध्या च सदोपपन्नाः। समस्तदोषैश्च सदा विहीनाः सर्वे सुरूपाश्च सदा महोत्सवाः। सर्वे मनोवाक्तनुभिः सदैव विष्णुं यजन्ते न तु कञ्चिदन्यम्। समस्तरत्नोद्भरिता च पृथ्वी यथेष्टधान्या बहुदुग्धगोमती। समस्तगन्धाश्च सदातिहृद्या रसा मनोहारिण एव तत्र। शब्दाश्च सर्वे श्रवणातिहारिणः स्पर्शाश्च सर्वे स्पर्शेन्द्रियप्रियाः। न कस्यचिद्दुःखमभूत् कथञ्चिन्न वित्तहानिश्च बभूव कस्यचित्। नाधर्मशीलो न च कश्चनाप्रजो न दुष्प्रजो नैव कुभार्यकश्च। स्त्रियो न चासन् विधवाः कथञ्चिन्न वै पुमांसो विधुरा बभूवुः। नानिष्टयोगश्च बभूव कस्यचिन्न चेष्टहानिर्न च पूर्वमृत्युः। यथेष्टमाल्याभरणानुलेपना यथेष्टपानाशनवाससोऽखिलाः। बभूवुरीशे जगतां प्रशासति प्रकृष्टधर्मेण जनार्दने नृपे। सब्रह्मरुद्रमरुदश्विदिवाकरादिमूर्धन्यरत्नपरिघट्टितपादपीठः। नित्यं सुरैः सह नरैरथवा नरैश्च सम्पूज्यमानचरणो रमते रमेशः। तस्याखिलेशितुरनाद्यनुगैव लक्ष्मीः सीताभिधात्वरमयत्स्वरतं रमेशम्। नित्या वियोगि परमोच्च निजस्वभावसौन्दर्यविभ्रमसुलक्षणपूर्वभावा। रेमे तया स परमस्वरतोऽपि नित्योन्नतप्रमदभारभृतस्वभावः। पूर्णोडुराजसु विराजितसन्निशासु दीप्यन्न शोकवनिकासु सुपुष्पितासु। गायन्ति चैनमनुरक्तधियः सुकण्ठा गन्धर्वचारणगणाः सह चाप्सरोभिः। तन्तुष्टुवुर्मुनिगणाः सहिताः सुरेशैराजान एनमनुयान्ति सदा प्रमत्ताः। एवं त्रयोदशसहस्रमसौ समास्तु पृथ्वीं ररक्ष विजितारिरमोघवीर्यः। आनन्दमिन्दुरिव सन्दधदिन्दिरेशो लोकस्य सान्द्रसुखवारिधिरप्रमेयः। शत्रुघ्नतो लवणमुल्बणबाणदग्धं कृत्वा चकारमधुरां पुरमुग्रवीर्यः। कोटित्रयं स निजघान तथासुराणां गन्धर्वजन्म भरतेन सताञ्च धर्मम्। संशिक्षयन्न यजदुत्तमकल्पकैः स्वं यज्ञैर्भवाजमुखसत्सचिवाश्च यत्र। अथ शूद्रपश्चर्यानि हतं विप्रपुत्रकम्। उज्जीवयामास विभुर्हत्वा तं शूद्रतापसम्। जङ्घनामासुरः पूर्वं गिरिजावरदानतः। बभूव शूद्रः कल्पायुः स लोकक्षयकाम्यया। तपश्चचार दुर्बुद्धिरिच्छन्माहेश्वरं पदम्। अनन्यवध्यन्तं तस्माज्जघान पुरुषोत्तमः। कुर्वन् स्वमांसैर्धात्रोक्तो मालां रामार्थमार्पयत्।
अगस्त्याय न साक्षात् तु रामे दद्यादयन् नृपः क्षुदभावमात्रफलदन्न साक्षाद् राघवेऽर्पितम् क्षुदभावमात्रमाकाङ्क्षन् मामसौ परिपृच्छति व्यवधानस्ततो रामे दद्याच्छ्वेत इति प्रभुः मत्वा ब्रह्मादिशन्मालां प्रदातुं कुम्भयो न ये तामगस्त्यकरपल्लवार्पितां भक्त एष मम कुम्भसम्भवः इत्यवेत्य जगृहे जनार्दनस्तेन संस्तुत उपागमत्पुरम् अथ केचिदासुरसुराः सुराणका इत्युरुप्रथितपौरुषाः पुरा ते तपः सुमहदास्थिता विभुं पद्मसम्भवमवेत्य चोचिरे भूरिपापकृतिनोऽपि निश्चयान्मुक्तिमाप्नुम उदारसद्गुणा इत्युदीरितमजोऽवधार्य तत्प्राह च प्रहसिताननः प्रभुः यावदेव रमया रमेश्वरन्नो वियोजयथ सद्गुणार्णवम् तावदुच्चमपि दुष्कृतं भवन्मोक्षमार्गपरिपन्थिनो भवेत् इत्युदीरितमवेत्य ते सुराः क्षिप्रमोक्षगमनोत्सुकाः क्षितौ साधनोपचयकाङ्क्षिणो हरौ शासति क्षितिमशेषतो भवन् ताननादिकृतदोषसञ्चयैर्मोक्षमार्गगतियोग्यतोज्झितान् मैथिलस्य तनया व्यचालयन्मायया स्म तनुवा स्वमार्गतः आज्ञयैव हि हरेस्तु मायया मोहितास्तु दितिजा व्यनिन्दयन् राघवो निशिचराहृतां पुनर्जानकीं जगृह इत्यनेकशः ब्रह्मवाक्यमृतमेव कारयन् पातयंस्तमसि चान्ध आसुरान् नित्यमेव सहितोऽपि सीतया सोऽग्निसाक्षिकमभूद्वियुक्तवत् तेन चान्धतम ईयुरासुरा यज्ञमाह्वयदसौ च मैथिलीम् तत्र भूमिशपथच्छलान् नृणान् दृष्टिमार्गमपहाय सा स्थिता गुरुं हि जगतो विष्णुर्ब्रह्माणमसृजत् स्वयं तेन तद्वचनं सत्सु नानृतं कुरुते क्वचित् नासत्स्वप्यनृतं कुर्याद्वचनं पारलौकिकम् ऐहिकं त्वसुरेष्वेव क्वचिद्धन्ति जनार्दनः निजाधिक्यस्य विज्ञप्त्यै क्वचिद् वायुस्तदाज्ञया हन्ति ब्रह्मत्वमात्मीयमद्धाज्ञापयितुं प्रभुः एकदेशेन सत्यं तु योग्येष्वपि कदाचन न विष्णोर्वचनं क्वापि मृषा भवति कस्यचित् एतदर्थोऽवतारस्तु विष्णोर्भवति सर्वदा प्रविश्य भूमौ सा देवी लोकदृष्ट्यनुसारतः रेमे रामेणावियुक्ता भास्करेण प्रभा यथा एवं रमालालितपादपल्लवः पुनश्च यज्ञैरयजत् स्वमेव वराश्वमेधादिभिराप्तकामो रेमेभिरामो नृपतीन् विशिक्षयन् रामस्य दृश्या त्वन्येषामदृश्या जनकात्मजा भूमिप्रवेशादूर्ध्वं सारे मे 700 समाः एवं विधान्यगणितानि जनार्दनस्य रामावतारचरितानि तदन्यपुंभिः शक्यानि नैव मनसापि हितानि कर्तुं ब्रह्मेशेषपुरुहूतमुखैः सुरैश्च तस्यैवमब्जभवलोकसमामिमां क्ष्मां कृत्वानुशासत उदीक्ष्य गुणान्धरायाः वैशेष्यमात्मसदनस्य हि काङ्क्षमाणा वृन्दारकाः कमलजं प्रतितच्छशंसुः आमन्त्य तैः सह विभुर्भगवत्प्रयाणं स्वीयाय सद्मन इयेष दिदेश चाथ रुद्रं स्वलोकगमनाय रघुत्तमस्य सम्प्रार्थने स च समेत्य विभुं ययाचे एकान्तमेत्य रघुपेण समस्तकालो रुद्रो जगादवचनं जगतो विधातुः वैशेष्यमात्मसदनस्य हि काङ्क्षमाणास्त्वामर्थयन्ति विबुधाः सहिता विधात्रा पुत्रस्तवेश कमलप्रभवस्तथाहं पौत्रस्तु पौत्रकवचो यदपि ह्ययोग्यम्
सम्भावयन्ति गुणिनस्तदहं ययाचे गन्तुं स्वसद्मनति पूर्वमितो भवन्तम् यत्कार्यसाधनकृते विबुधार्थितस्त्वं प्रादुश्चकर्थ निजरूपमशेषमेव तत्साधितं हि भवता तदितस्वधाम क्षिप्रं प्रयाहि हर्षं विबुधेषु कुर्वन् अथ तनुस्त्वपराहरस्य दुर्वासनामयुगिहागमदाशु रामं मां भोजयक्षुधितमित्यसकृद्ब्रुवाणा सिद्धन्न देयमुत साध्यमपीति वाचं श्रुत्वास्य वाक्समयजातमुरुस्वहस्तात् अन्नं चतुर्गुणमदादमृतोपमानं रामस्तदाप्यबुभुजेऽथ मुनिः सुतुष्टः तृप्तो ययौ च सकलान् प्रतिकोपयानः कश्चिन्न मेऽर्थितवरं प्रतिदातुमीशः एवं प्रतिज्ञकरुषिः सहितत्प्रतिज्ञां मोघाञ्चकार भगवान् न तु कश्चिदन्यः तस्मिञ्छिवे प्रतिगते मुनिरूपके च याहीति लक्ष्मणमुवाच रमापतिः सह एकान्ते तु यदा रामश्चक्रे रुद्रेण संविदम् द्वारपालं सकृतवांस्तदा लक्ष्मणमेव सः यद्यत्र प्रविशेत् कश्चिद्धन्मित्वेति वचो ब्रुवन् तदन्तरागतं ऋषिन् दृष्ट्वा मन्यत लक्ष्मणः दुर्वाससः प्रतिज्ञातु रामं प्राप्यैव भज्यताम् अन्यथा त्वयशो रामे करोत्येष मुनिर्ध्रुवम् राघवो घ्नन्नपि तु मां करोत्येव दयां मयि इति मत्वा ददौ मार्गं स तु दुर्वाससे तदा स्वलोकगमनाकाङ्क्षी स्वयमेव तु राघवः इयं प्रतिज्ञा हेतुः स्यादिति हन्मीति सोऽकरोत् अत्यन्तबन्धुनिधनं त्याग एवेति चिन्तयन् या हि स्वलोकमचिरादित्युवाच स लक्ष्मणम् युक्तस्य ययौ जगद्भवभयध्वान्तच्छिदं राघवं ध्यायन्नाप च तत्पदं दशशतैर्युक्तो मुखाम्भोरुहैः आसीच्छेषमहाफणी मुसलभृद्दिव्याकृतिर्लाङ्गलीपर्यङ्कत्वमवापयो जलनिधौ विष्णोः शयानस्य च अथ राघवस्वभवनोपगतौ विदधे मतिं सहजनैरखिलैः समघोषयच्च य इहेच्छति तत्पदमक्षयं सपदि मैत्विति सः श्रुत्वा तु तद्य इह मोक्षपदेच्छवस्ते सर्वे समाययुरथा तृणमापिपीलम् रामाज्ञया गमनशक्तिरभूतृणादेर्ये तत्र दीर्घभविनो न हि ते तदैच्छन् संस्थापयामास कुशं स्वराज्ये तैः साकमेव चलवं युवराजमीशः संस्थाप्य वालितनयं कपिराज्य आशु सूर्यात्मजोऽपि रघुवीरसमीपमायात् अथाह वायुनन्दनं स राघवः समाश्लिषन् तवाहमक्षिगोचरः सदा भवामि नान्यथा त्वया सदा महत्तपः सुकार्यमुत्तमोत्तमम् तदेव मे महत्प्रियं चिरं तपस्त्वया कृतम् दशास्य कुम्भकर्णकौ यथा सुशक्तिमानपि जघन्थनप्रियाय मे तथैव जीवकल्पकम् पयोब्धिमध्यगञ्च मे सुसद्मचान्यदेव वा यथेष्टतो गमिष्यसि स्वदेहसंयुतोऽपि सन् यथेष्टभोगसंयुतः सुरेशगायकादिभिः समीड्यमानसद्यशा रमस्व सदा तवेप्सितन्न किञ्चन क्वचित् कदाचिदेव वा मृषा भवेत्प्रियश्च मे पुनः पुनर्भविष्यसि इतीरितो मरुत्सुतो जगाद विश्वनायकम् विधेहि पादपङ्कजे तवेश भक्तिमुत्तमाम् सदा प्रवर्धमानया तया रमेऽहमञ्जसा समस्तजीवसञ्चयात् सदाधिका हि मेस्तु सा नमो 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 नतोऽस्मि ते सदा पदम् समस्तसद्गुणोच्छ्रितं नमामि ते पदं पुनः जगामधाम चात्मनस्तृणादिना सहैव सह खगामृगास्तृणादयः पिपीलिकाश्च गर्दभाः
तदा सुरुत्तमा यतो नृवानरास्तु किं पुनः सदैव रामभावनात् सदा सुतत्त्ववेदिनः यतो भवंस्ततस्तु ते ययुः पदं हरेस्तदा स तैः समावृतो विभुर्ययौ दिशन्तदोत्तराम् अनन्तसूर्यदीधितिर्दुरन्तसद्गुणार्णवः सहस्रसूर्यमण्डलज्वलत्किरीटमूर्धजः सुनीलकुन्तलावृतामितेन्दुकान्तिसन्मुखः सुरक्तपद्मलोचनः सुविद्युदाभकुण्डलः सुहासविद्रुमाधरः समस्तवेदवाग्रसः दिवाकरौघकौस्तुभप्रभासकोरुकन्धरः सुपीवरोन्नतोरुसज्जगद्भरांसयुग्मकः सुवृत्तदीर्घपीवरोल्लसद्भुजद्वयाङ्कितः जगद्विमथ्यसंभृतस्य रोस्य दक्षिणे करे स्वयं सतेन निर्मितो हतो मधुश्च कैटभः शरेण येन विष्णुना ददौ च लक्ष्मणानुजे सशत्रुसूदनो वधीन्मधोः सुतं रसाह्वयम् शरेण येन चाकरोत्पुरीं च माधुराभिधाम् समस्तसारसम्भवं शरं दधारतङ्करे स वाममाहुना धनुर्दधार शार्ङ्गसंज्ञितम् उदारबाहुभूषणः शुभाङ्गदः सकङ्कणः महाङ्गुलीयभूषितः सुरक्तसत्कराम्बुजः अनर्घ्यरत्नमालया वनाख्यया च मालया विलासि विस्तृतो रसा बभार च श्रियं प्रभुः स भूतिवत्सभूषणस्तनूदरे वलित्रयी उदारमध्यभूषणोल्लसत्तडित्प्रभाम्बरः करीन्द्रसत्करोरुयुक्सुवृत्तजानुमण्डलः क्रमाल्पवृत्तजङ्घकः सुरक्तपादपल्लवः लसद्धरिन्मणिद्युतीरराजराघवोऽधिकम् असङ्ख्यसत्सुखार्णवः समस्तशक्तिसत्तनुः ज्ञानन्नेत्राब्जयुग्मान् मुखवरकमलात् सर्ववेदार्थसारान् तन्वा ब्रह्माण्डबाह्यान्तरमधिकरुचा भासयन् भासुरास्यः सर्वाभीष्टाभये च स्वकरवरयुगेनर्थिनामादधानः प्रायाद्देवाधिदेवः स्वपदमभिमुखश्चोत्तराशां विशोकाम् दध्रेच्छत्रं हनूमान् स्रवदमृतमयं पूर्णचन्द्रायुताभं सीतासैवाखिलाक्ष्णां विषयमुपगता श्रीरितिः ह्रीरथैका द्वेधा भूत्वा दुधावव्यजनमुभयतः पूर्णचन्द्रांशुगौरं प्रोद्यद्भास्वत्प्रभाभा सकलगुणतनुर्भूषिता भूषणैः स्वैः साक्षाच्चक्रतनुस्तथैव भरतश्चक्रं दधद्दक्षिणेनायात् सव्यत एव शङ्खवरभृच्छङ्खात्मकः शत्रुः अग्रे ब्रह्मपुरोगमाः सुरगणा वेदाश्च सोङ्कारकाः पश्चात् सर्वजगज्जगामरघुपं यान्तन्निजं धामतम् तस्य सूर्यसुतपूर्ववानरा दक्षिणेन मनुजास्तु सव्यतः रामजन्मचरितानि तस्य ते कीर्तयन्त उचथैर्द्रुतं ययुः गन्धर्वैर्गीयमानो विबुधमुनिगणैरब्जसम्भूतिपूर्वैश्वेदोदारार्थवाग्भिः प्रणिहितसुमनाः सर्वदा स्तूयमानः सर्वैर्भूतैश्च भक्त्या स्वमिषनयनैः कौतुकाद् वीक्ष्यमाणः प्रायाच्छेषगरुत्मदादिकनिजैः संसेवितं स्वं पदम् ब्रह्मरुद्रगरुडैः सशेषकैः प्रोच्यमानसुगुणोरुविस्तरः आरुरोह विभुरम्बरं शनैस्ते च दिव्यवपुषो भवंस्तदा अथ ब्रह्मा हरिं स्तुत्वा जगादेदं वचो विभुम् त्वदाज्ञया मया दत्तं स्थानं दशरथस्य हि सूत्वा तु भरतन्नैषा गच्छेत निरयानिति तथापि सा यदावेशाच्चकार त्वय्यशोभनम् निकृतिर्नाम सा क्षिप्ता मया तमसि शाश्वते कैकयी तु चलाल्लोकान् प्राप्ता नैवाचलान् क्वचित्
पश्चाद्भक्तिमती यस्मात् त्वयि सा युक्तमेव तत् मन्थरा तु तमस्यन्धे पातिता दुष्टचारिणी सीतार्थं ये त्वनिन्दं स्त्वान्तेऽपि याता महत्तमः प्रायशो राक्षसाश्चैव त्वयि कृष्णत्वमागते शेषा यास्यन्ति तच्छेषा 28 कलौ युगे गते 4सहस्राब्दे तमोगास्त्रिशतोत्तरे अथ ये त्वत्पदाम्भोजमकरन्दैकलिप्सवः त्वया सहागतास्तेषां विधेहि स्थानमुत्तमम् अहं भवः सुरेशाद्याः किङ्कराः स्मतवेश्वर यच्च कार्यमिहास्माभिस्तदप्याज्ञापयाशुनः इत्युदीरितमाकर्ण्यशतानन्देन राघवः जगादभावगम्भीरं सुस्मिताधरपल्लवः जगद्गुरुत्वमादिष्टं मया ते कमलोद्भव गुरुवादेशानुसारेण मयादिष्टा च सद्गतिः अतस्त्वया प्रदेया हि लोका येषां मदाज्ञया हृदि स्थितं च जानासि त्वमेवैकः सदा मम वैष्णवान् सन्ततत्वाच्च नाम्ना सान्तानिकान् विभुः ते जरामृतिहीनाश्च सर्वदुःखविवर्जिताः संसारमुक्तान्यवसंस्तत्र नित्यसुखाधिकाः ये तु देवा इहोद्भूता नृवा नरशरीरिणः ते सर्वे स्वांशितामा पुस्तन्मैन्दविविधावृते असुरावेशतस्तौ तु नराममनुजग्मतुः पीतामृतौ पुरा यस्मान्मम्रतुर्न च तौ तदा तयोश्च तपसा तुष्टश्चक्रे तावजरामरौ पुरा स्वयंभूस्तेनोभौ दर्पादमृतमन्थने प्रसह्या पिबतान् देवैर्देवांशत्वादुपेक्षितौ तस्माद्दोषादापतुस्तावासुरं भावमूर्जितम् अङ्गदः कालतस्त्यक्त्वा देहमापनिजान्तनुम् रामाज्ञयैव कुर्वाणो राज्यं कुशसमन्वितः विभीषणश्च धर्मात्मा राघवाज्ञापुरस्कृतः सेनापतिर्धनेशस्य कल्पमावीत्स राक्षसान् रामाज्ञया जाम्बवांश्चन्यवसत्पृथिवीतले उत्पत्त्यर्थं जाम्बवत्यास्तदर्थं सुतपश्चरन् अथो रघूणां प्रवरः सुरार्चितः स्वयैकतन्वान्यवसत्सुरालये द्वितीयया ब्रह्मसदस्यधीश्वरस्तेनार्चितोऽथा परया निजालये तृतीयरूपेण निजं प्रदं प्रभुं व्रजन्तमुच्चैरनुगम्य देवताः अगम्यमर्यादमुपेत्य चक्रमाद्विलोकयन्तोऽतिविदूरतोऽस्तुवन् ब्रह्मा मरुन्मारुतसूनुरीशः शेषो गरुत्मान् हरिजः शक्रकाद्याः क्रमादनुव्रज्य तु राघवस्य शिरस्य थाज्ञां प्रणिधाय निर्ययुः स्वं स्वं च सर्वे सदनं सुराययुः पुरन्दराद्याश्च विरिञ्च पूर्वकाः मरुत्सुतोऽथो बदरीमवाप्य नारायणस्यैव पदं सिषेवे समस्तशास्त्रोद्भरितं हरेर्वचो मुदा तदा श्रोत्रपुटेन संभरन् वदंश्च तत्त्वं विबुधर्षभाणां सदा मुनीनां च सुखं ह्युवास रामाज्ञया किं पुरुषेषु राज्यं चकाररूपेण तथा परेण रूपैस्तथान्यैश्च समस्तसद्मन्युवास विष्णोः सततं यथेष्टम् इत्थं स गायञ्छतकोटिविस्तरं रामायणं भारतपञ्चरात्रम् वेदांश्च सर्वान् सहितब्रह्मसूत्रान् व्याचक्षाणो नित्यसुखोद्भरोऽभूत् रामोऽपि सार्धं पवनात्मजेन स सीतया लक्ष्मणपूर्वकैश्च तथा गरुत्मत्प्रमुखैश्च पार्षदैः संसेव्यमानोऽन्यवसत्पयोब्धौ कदाचिदीशः सकलावतारानेकं विधायाहि पतौ च शेते पृथक् च संव्यूह्य कदाचिदिच्छया रेमे रमेशोऽमितसद्गुणार्णवः इत्यशेषपुराणेभ्यः पञ्चरात्रेभ्य एव च
भारताच्चैव वेदेभ्यो महारामायणादपि परस्परविरोधस्य हानान्निर्णीय तत्त्वतः युक्त्या बुद्धिबलाच्चैव विष्णोरेव प्रसादतः बहुकल्पानुसारेण मयेयं सत्कथोदिता नैकग्रन्थाश्रया तस्मान्नाशङ्ख्यात्र विरुद्धता क्वचिन्मोहायासुराणां व्यत्यासः प्रतिलोमता उक्ता ग्रन्थेषु तस्माद्धिनिर्णयोऽयं कृतो मया एवञ्च वक्ष्यमाणेषु नैवाशङ्ख्या विरुद्धता सर्वकल्पसमश्चायं पारम्पर्यक्रमः सदा शतं दुर्योधनादींस्ते दर्शयिष्य इति प्रभुः भीमसेनहतास्ते तु ज्ञायन्ते बहुवाक्यतः विस्तारे भीमनिहताः संक्षेपेऽर्जुनपातिताः उच्यन्ते बहवश्चान्ये पुंव्यत्याससमाश्रयात् विस्तारे कृष्णनिहता बलभद्रहता इति उच्यन्ते च क्वचित् कालव्यत्यासोऽपि क्वचिद् भवेत् अनिर्णये तु कृष्णस्य पूर्वमुक्ता गतिस्ततः व्यत्यासास्त्वेवमाद्याश्च प्रातिलोम्यादयस्तथा दृश्यन्ते भारताद्येषु लक्षणग्रन्थतश्च ते ज्ञायन्ते बहुभिर्वाक्यैर्निर्णयग्रन्थतस्तथा तस्माद्धिनिर्णयग्रन्थानाश्रित्यैव च लक्षणम् बहुवाक्यानुसारेण निर्णयोऽयं मया कृतः उक्तं लक्षणशास्त्रे च कृष्णद्वैपायनोदिते त्रिभाषां यो न जानातिरीतीनां शतमेव च इत्यन्येषु च शास्त्रेषु तत्र तत्रोदितं बहु व्यत्यासः प्रातिलोम्यं च गोमूत्री प्रघसस्तथा उक्षणः सुधुरः साधुः सप्तभेदाः प्रकीर्तिताः इत्यादिलक्षणान्यत्र नोच्यन्तेऽन्यप्रसङ्गतः अनुसारेण तेषां तु निर्णयः क्रियते मया तस्मान्निर्णयशास्त्रत्वाद्ग्राह्यमेतद्बुभूषुभिः इतीरिता रामकथा परामया समस्तशास्त्रानुसृतेर्भवापहा पठेदिमां यः शृणुयादथापि वा विमुक्तबन्धश्चरणं हरेर्व्रजेत् इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये श्रीरामचरिते उत्तरकाण्डकथानिरूपणं नाम 9मोऽध्यायः। श्रीमध्वेषार्पणमस्तु।